पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रदितच्च दस्रः तमेवं विद्वानमृतिः भवति नान्यपन्था अयनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवम् अक्षरं परमं प्रभुं विश्वता परमं नित्यं विश्वं नारायणगं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगं शाश्वतगं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानां परायणः नारायण परोध्याता ध्यानं नारायण परः नारायण परं ब्रह्म तत्त्वं नारायण परः यच्च किञ्चित् जगत् सर्वं दृश्यते श्रूयतेऽपि वा अन्तर्बहिर्च तत्सर्वं व्याप्य नारायण स्थितः अनन्तमव्ययं कविकुं समुद्रेऽन्तं विश्वशम्भुवं पद्मकोशप्रतीकाशकं हृदयं शाप्यधोमुखम् अधो निष्ठाव्यतस्यान्ते तु नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्ततुकं शिराभिस्तुलं बध्याकोशसन्निभं तस्यान्ते सुश्रुतं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठितम् तस्य मध्ये महानग्निर्विश्वार्चिर्विश्वतोमकः सोग्रबुद्विभजन्तिष्ठन्नाहारमजनकविः सन्तापयति स्वं देहमापादतलमस्तकम् तस्य मध्ये वह्निशिखा अनियोध्वा व्यवस्थितः नीलतो यदमध्यस्थाधिध्वल्लेकेवभास्वराः निवारशोकवर्तन्वी पीताभास्वराः तस्य शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म सशिवस्येन्द्र स्वक्षर परमेश्वरात् ॐ राजाधिराजाय प्रसह्य साहिने नमो वयं वै श्रवणाय कुर्महे समेतान् कामकामयमह्यम् कामेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरो नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु त्वं यज्ञस्त्वं वषट्कारास्त्रकम् इन्द्रस्त्वं रुद्रस्त्वं ब्रह्मत्वं प्रजापतिः त्वं तदा पापो ज्योतिरसामृतं ब्रह्मभूर्भुवस्वरम् अधैतं विष्णवे चरुं निर्वपति यज्ञो वै विष्णुः यज्ञ एवान्ततः प्रतिष्ठति सोत्रजुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठाय स्वाहेति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णु प्रचोदयात् ॐ शान्ति शान्ति शान्तिः ॐ शन्नो मित्रस्य वरुणः शन्नो भवद्वर्यमा शन्नो इन्द्रो बृहस्पतिः शन्नो विष्णुरुरुक्रमः नमः ब्राह्मणे नमस्ते वायुः त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मा वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् अवतु भक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ शन्नो मित्रस्य वरुणः शन्नो भवद्वर्यमा शन्नो इन्द्रो बृहस्पतिः
शन्नो विष्णुरुक्रमः नमः ब्राह्मणे नमस्ते वायुः त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्मावादिशं ऋतमवादिशं सत्यमवादिशं तन्मामावेत् तद्भक्तारमावेत् अविन्माम् अविन्वक्तारम् ॐ शान्ति शान्ति शान्तिः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ तच्चम्योरावृणीमहे घातुं यज्ञाय घातुं यज्ञपतये दैवीं स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेषजं शन्नो अस्तु द्विपदे शञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः विषण्णा शिथिलाच्च पीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखा सुखिनो भवन्तु। जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ। అని మీరు పూజ పైన ఉంటారేమో जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ जय जगन्नाथ स्वामी जय जगन्नाथ